बिल्वाष्टकम्। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पितं त्रिशैतैर्बिल्वपत्रैश्च अर्चित्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पितम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारं एकबिल्वं शिवार्पितम्। सालग्रामेषु विप्रेषु तटाके वनकूपयोः यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पितम्। दन्तकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पितम्। एकञ्च बिल्वपत्रैश्च कोटियज्ञफलं लभेत्। महादैवस्य पूजार्थम् एकबिल्वं शिवार्पितम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनं गयाप्रयागमे दृष्ट्या एकबिल्वं शिवार्पितम्। उमया सह देवेशं वाहनं नन्दिशङ्करम् मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पितम्।